श्रीशङ्कर उवाच यः पूजयेत् परमात्मानं श्रीमुष्णीशं महाप्रभुं वराहस्य सहस्रस्न नाम्नां पुष्पसहस्रैः आहतकण्टकसाम्राज्यं लभेतेनत्र समस्यस्य। श्रीपार्वती उवाच किं तन्नाम सहस्रं मे येन साम्राज्यम् आपुण्यात् ब्रूतिशङ्कर तत्प्रीत्या वराहस्य महात्मनः श्रुत्वा वराहमाहात्म्यं न तृप्तिर्जयति कवचित् को नु प्रेत्तनुभृत् गुणसारविदां वराज। श्रीशङ्कर उवाच शृणु देवी प्रकस्यामि पवित्रं मङ्गलं परं ध्यानं यशस्या मनुष्यां गोप्याद् गोप्यतरं महत् इदं पुराणकश्यपि प्रोक्तां गोप्यं तव्यापि च तथापि च प्रवक्ष्यामि मदङ्गारशरीरिणी सदाशिवो ऋषिः सस्य वराहो देवता स्मृतः छन्दो अनुष्टुप् विश्वनेता कीलाकं च सराङ्गरभृत् क्रीं बीजम् अस्त्रं कीङ्कारः कवचं श्रीमिहोच्यते विश्वात्मा परमात्मा मन्त्रो मन्त्रराजमुद्रेते हुङ्कारहृदय निश्य वराहेति मूर्धनि भूद्भुवः श्वः सिकाहं च नेत्रयो भूपतिं न्यस्येत् सर्वज्ञा नमो अस्त्रं च श्रीं ह्रीं क्लीं हूं च भूमपि हां हीं हूं हैं हौं हैति सीयवाङ्ग्यङ्गुस्तद्व्यधिक च एवं स्वागतकृतज्ञासु मन्त्रमिदीयत्रेत् जित्योद्योगप्रियनेत्य यज्ञपुरुस्तो वृक्कोर्दर्थः शूत्रक्लृतो शूत्रं च चतुर्मूर्ति चतुर्भुजः श्रीवराहो भुवरानः परञ्ज्योतिपरात्परः परमपुरुषसिद्धः विभुन् व्योमचरै बली अद्विद्वे परां ब्रह्म सच्चिदानन्दविग्रहः निर्द्वन्द्वो निर्काङ्कारो निर्मायो निश्चलो मनः विष्टियो विश्वरूपश्च विश्वदुर्ग विश्वभावनः विश्वात्मा विश्वनयनश्च विमलो वीर्यवर्धनः विश्वकर्मा विनोदी च विश्वेषु विश्वमङ्गलः विश्वो वसुधरनाथो वसुरेद्विरोधहृत् हिरण्यागर्भो हरिहर्गभ्यो दैत्यारहरिसेवितः महात्तपा महादर्शो मनोज्ञो नैकसाधनः सर्वात्मा सर्ववामितः सर्वसाक्षी सदाम्बतिः सर्वंग सर्वभूतात्मा सर्वदोषो विवर्जितः
सर्वभूताहितो सर्वैः सतै सत्य व्यवस्थितः सत्यकर्मा सत्यपतिः सर्वावशिष्टप्रियो मतः। आदिद्यानोः हर्ता मृहङ्ग्यो नित्यं प्रियः बलवीरं तपं श्रेष्ठो गुणकर्ता गुणैनी बली अनानत् परमात्मो मन्त्रः सर्वभावविद्यः सहस्रनामच्च अनन्तो अनन्तारूपो रमेश्वरः अगण्डन्यो अपारो निरकारो निरायुधः अमोघदुर्ग अमेध्यात्मा वेदवेद्यो विशासम्पतिः विहुक्ति विभवो भव्यो भवाहेनो भवावन्त्कः भक्तप्रियः पवित्राङ्घ्रि सुनास पवचाचितः भजनीय गुणो अदृश्यो बदरो भद्रयशना हरिः वेदान्तकृत वेदवान्द्यो वेदान्त्यायन तत्परः वेदगोप्तो धर्मगोप्ता वेदामार्गप्रवर्तकः वेदान्तो वेद्यो वेदात्मा वेदातीतो जगत्प्रियः जगद्धारो जनाद्याक्षो जगदीशो जनेश्वरः सहस्रम्योऽसु सत्यमाहे हेमाङ्गो हेमभूषेणः हरिदाश्वप्रियो नित्यो हरिपूर्णो हलायुधः अम्बुजाक्षो अम्बुजधारो निजारश्च निरकङ्कुशः निष्ठो नित्यसन्तोषो नित्यानन्दपदप्रदः निर्जने निर्लामो निर्गुणो अधिगुणान्वितः महामायो महावीर्यो महातेजो महादातः मनो अग्निन मायवी मनोत्मो माननासनः मनोदो मणिमानः कल्पो महात्कल्पो महेश्वरः महावीर्पिमानापतिः मनास्पतिः ईश्वरः अक्षोबाधध्यण अनन्ति अनिदेशो अपराजितः अजो अनन्तो अप्रमेयश्च सदानन्दो जनप्रियः अनन्तो गुणगम्भीरः उग्रकृत् परिवेशतनः जितेन्यो जितेन्द्रदो जितामृतो जयोन्यनः सर्वर्षितरित्राः सर्वहृदान्त्रनिवासकः अन्तरात्मा परमात्मा च सर्वात्मा सर्वकारकः गुरुकविः कीर्तिकाणः कञ्जाक्ष कनकवाहनः सुशर्मा वरदाशार्ङ्गी शुदासाभिस्तदप्रभुः जिलिकतानया प्रस्ति जिल्लिका मुक्तदाकहद्भू गुणचित्कतिः काल गुरुताकोलसरम्पः कीरिकृपाग्वे स्वामी सर्वदृक् सर्वगोचरः योगाचारो मतो वस्तु
ब्रह्मण्यो वेदसत्मगः महाभूषदश्चैव महादेवो मनोरमः ऊर्ध्वभाव इव स्थूलो सीदेस्ये पतिः कखनिः दीर्घायुशङ्करकेशी चूत्रे मेघो निशबन्धः अघोरः सुप्तवाकः शुभुर्मान्यसुवत्सलः साराभृत् सर्वशास्त्र च सर्वग्रह सदा गतिः सूर्यचन्द्रः कोच्च देवमन्त्री बुरुकसहिः राहुकेतु ग्रहपतिः यज्ञत्यो यज्ञसाधनन्दनः सहस्रात् सहस्रदाक्षः सोमकान्तसुधाकरः यज्ञो यज्ञपतिः यज्ञाहि यज्ञानो यज्ञो यज्ञहानः यज्ञकृत् यज्ञगुण्यो यज्ञकृत् यज्ञसाधकः इडा गर्भवस्त्रत्कर्णो यज्ञकर्म फलप्रदानः गोपीति श्रीपति गोनः त्रिकल्यासुचित्रवाहः शिवशिवत्र सूरव शिवशिरेश शिवश्चित्रः शुद्धसद्वसुरातिङ्गः क्षेत्रज्ञो अक्षराधिकृत् शङ्खीचक्री गदेकघी बत्मी चन्दा पराक्रमः चन्दकी कलशङ्क्री स्वयंभूग्र्यो भुविहु सदाचार सदारम्भो दुराचार निवातः ज्ञानो ज्ञानप्रियो अवज्ञो ज्ञानन्दो अज्ञानादो यमी लयोको विदाहरी च सामगानप्रियो गतिः यज्ञमूर्ति ब्रह्मचारी यज्ञो यज्ञप्रियो हरिः सूत्राक्ष चतुर्मूर्ति चतुर्भुजः त्रियेत्मः त्रिलोक्ष त्रिदोतात्मा कोशोज्ज्वलः श्रीवत्सलाञ्छनः श्रीमान् श्रीधरो भूतारो अद्भुतकरः वरुणो वारुविर्विक्षो वृषभो वर्धनो वरः युगाकृत्य युगावर्तः पक्षो माशरुतिगुणः वस्त्रो वत्सलो वेद शिविपिष्टः सनातनः इन्द्रप्तो भयात्रता जुत्रपि चुत्रहासनः महाभक्तो महाघोरो महादीप्ति महाव्रताः महाबाधो महाकालो महाकायो महाबालः गंभीरा घोष गंभीरो गभीरो गुरुश्वः ओंकार गर्भो अन्युग्रो वसस्ताग्रो कुसात्सनः भूयान बहुत्मा भूताम विश्वकर्मा विश्वापतिः विवसायो अकर्मकश्च विदेयो अभ्योदेतु महः बलबीन बलवान्दनी वर वग्रहमस्त्रो वशो वसी
सिद्ध सिद्धि प्रदा साध्यः सिद्ध संकल्प उजूर्जवान् धृता हि असहाश्च सुमुखो बदामो मुखः वशुर्वो वसुर्मनासाम शरीरो वसुधा प्रदः पीताम्बरी वासुदेवो वामनो ज्ञानपञ्जरः नित्यतृप्ता निराकादारो निश्चङ्गो निरजितामरः नित्यमुक्तो निर्विबन्धो मुक्त्यवन्द्यो मुरात्कन्दः बन्धको मोचको रुद्रो युच्छन्ये विमार्दनः प्रशानो निषिद्धात्मा बिष्कुप्रियो ऋजुः महात्मासो बिष्कुरूपी महास्गन्धो महासदः मनोज्वः कलात्कालो कालमृत्यु समाजितः प्रसन्नो निर्विभावनश्च भुवितारिधरासदः वशनो विश्वाः वाशवो वशवो प्रियग सिद्धयोगी सिद्धिकामः सिद्धिकाम शुभद्रत् अजयो विजयेन्द्रदृश्च विषेज्ञो विभावस्सुः ईचामात्र जगत्रश्च भूरुभङ्गनिदन्ताङ्कलः महादेवको दिकेशो मुनिमान्यो मुनीश्वरः महाकाव्यो वज्रकायो वरदा वायुवाहनः वदान्यो वज्रभेदी च मधुघृत् कलिदोसहात् वासेगेयो वजसनो वनस्पत्यो मनोरमः सुब्रह्मण्यो ब्रह्मदनो ब्रह्मण्यो ब्रह्मवर्धनः विष्टम्भी विश्वगश्च विश्ववाहो विश्वतो मुखः अतुलो वश्वेग अर्कः सामर्थ साम्राज्यदायकः शक्तिप्रिया शक्तिरूपो मारशक्ति विभाञ्जनः स्वतन्त्रः सर्वतन्त्रज्ञो मीमांसमात्मगुणाकरः अनिर्भयो श्रेषो नित्यश्री नित्यमङ्गलः नित्योत्सव नित्यानन्दो नित्यभेदी निराश्रयः अनुश्चरो भवादेशो ब्रह्मज्ञो कलाप्रियः गोपरामहिताचारो जगत्ताति महाव्रतः दुर्वश्च सदा देयो दुर्वासे विबोधनः दुरापो दुर्दीयं गोप्यो दुरागसंप्यः वृषापति कपिकरीयः कारणकर्मः ज्योतिषाणां मदानो ज्योतिः ज्योतिचक्रप्रवर्तकः प्रथमो मध्यतरः सुखितनोग्रकरावयहान् सुरूपश्च सदा वेद सुमुखो सुजनप्रियः महाव्याकरणाचार्यक
शिक्षा कल्प प्रवर्तकः स्वच्छ चम्प्योऽसु श्वेतान विनाश्चनः साहसी सर्वदाता च समतो अण्डितो सकृत् कामरूपो कामपालः सुतीर्यो अत समाकरः ज्वाला विशालश्च परो वेदकृज्जनवर्धतनः वेदो वैद्यो महावेदे वीरः विश्वमहः ईतास्त्रगृहश्च वै बृहर्नो निग्रो अग्नियः उस्तवसनिश्च सुप्रापि प्रकटभाद्रतः सर्वोदरासाली शुरूप सप्रमोदनः चकुर्की श्री सप्तपाणः सिंहस्कंदो त्रिमीकणः सुधाकाबान्त्रो अरिगण्य सुरं देयो सुलोचनः तत्त्वे तत्त्वगोप्ता च परातत्त्वै परात्प्रजाकरः ईशान ईश्वरो आद्यकुशो मादामेरो अमोघदृक् वेदप्रदेववादी च स्वाद्वैतपरिनिष्ठितः भागाहारी वमोशकरो निमिष्टो निमित्तो कृत निदन्तो नियमो यन्त नदाङ्को नन्दिवर्धनः सद्मिकी महादुसिंहो ब्रह्ममायो ब्रह्मतत्परः वेदाङ्कृत नाम च अनन्त नाम शब्दगागी कृपः दम्भो दम्भकरो दम्भवंशो वंशको वराहः अजनिर्जिर्च सुराधन्यो शून्यो युगान्तरः धर्मरोम्ब बुद्धशक्षो मानो कुलो मदो ततः सन्तसु सन्दरु सूक्ष्मः प्रत्ययः च चण्डसादाशनः वृत्तनाशो महाग्रीवः शम्भुग्रीवो महार्ण्यनः वेदवासो देवेदभूतिः अंतर्ज्ञात्मा हृदाचलः महाभागो महास्पर्शो महामात्रो महामणः महाधरो महोत्सश्च महाजीवो महात्मुकः पुष्करात्तुं प्रक्रियेणी स्थावनस्थितिमात्रः स्वादष्ट समरश्च वेदार्थ सूत्मदातिः वेदसीरा पराकस्मा प्रमोद सामज्ञाननः अंतर्बाह्यो भवितात्मा महादाशो दिवास्पतिः